ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे सप्तसप्ततितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र धृज इति धातोः आरभ्य अजगतिक्षेपणयोः इति धातुं यावत् क्रियापदानि अस्माभिः उक्तानि दृष्टानि। मध्ये तत्र तत्र अर्थगतः सिद्धान्तगतश्च विशेषोऽपि पठितः। तत्र धृज इति धातुस्तु सप्तदशोत्तरद्विशततमः धातुः। अज इति धातुस्तु तत्र 30-अधिक-200तमः धातुः। तत्र अस्माकं सैद्धान्तिकः विचारः प्रवर्तते। तत्र लटि तु अजति अजतः अजन्ति, अजसि अजथः अजथ, अजामि अजावः अजामः इत्यादीनि रूपाणि दृष्टानि। परन्तु आर्धधातुकविषये गम्यमाने विशिष्टा काचित् व्यवस्था अजधातुम् आदाय तत्र उच्यमाना वर्तते ग्रन्थकारेण। तत्र अजेर्व्यघञपोः इति इत्यत्र अस्माभिः सिद्धान्तः पठ्यमानः वर्तते। इदं सूत्रम् अस्माभिः पठ्यमानं वर्तते, यद्यपि अस्य सूत्रस्य अर्थः अस्माभिः गते पाठे चर्चित एव। तत्र अजेर्वी इत्ययम् आदेशः स्यात् आर्धधातुकविषये घञमपञ्च वर्जयित्वा इति सूत्रस्य अर्थः दृष्टः। तत्र कुतः आर्धधातुकविषये इति अर्थः अत्र क्रियते चेत् यङन्तं वेवीयते इत्यादिरूपं सिद्ध्येत्, तदर्थम् इत्यादीनि रूपाणि सिद्ध्येयुः, तदर्थम्। अन्यथा अजधातोः हलादित्वाभावात् यं परकत्वाभावे तत्र नाम यङ् इति आर्धधातुकसंज्ञकं यद् वर्तते तस्य परकत्वाभावे वि इति आदेश एव न स्यात्। वि इति आदेश एव न यदि स्यात् तर्हि तत्र वेवीयते इति रूपं न स्यात्। किञ्च अज इत्यस्मात् धातोः यङ् नोत्पद्येत वा न वा। अतः तत्र अयं कश्चन विचारः तत्र उक्तः, नाम आर्धधातुके विवक्षिते इति विषयसप्तमीम् आश्रित्य एतादृशः अर्थः अत्र ग्राह्यः। परसप्तमी तु अत्र नाश्रयणीया इति। समीचीनं। ततः एवं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। आर्धधातुक इति परसप्तम्याश्रयणेन तु वेवीयते इति न स्यात्। विभावात् प्राक् अजादित्वात् यङसम्भवात्। विषयसप्तम्याश्रयणे तु यङि विवक्षिते विभावे सति हलादित्वात् यङ् निर्बाधः। अघञपोः किं घञ् समाजः समुदोरजः पशुषु इति समजः इति। एतावान् विषयः अस्माभिः गते पाठे श्रुतः। तत्र अग्रे किं कथयति व्याख्याता तदस्माभिः इदानीं पठनीयं वर्तते। एवञ्च
सप्तसप्ततितमः एषः पाठः गतपाठः सम्पन्नः। अधुना तावत् भुवादिप्रकरणस्य अस्य अष्टसप्ततितमः पाठः अस्माकं क्रमे आरब्धो भवति। कथा इति व्याख्याता अत्र अघञपोः इति न वक्तव्यम्, एवं खलु। प्रकृते अजेर्वि इत्येव वक्तव्यं। कुतः? वालिटि इत्यतः वा इत्यनुवर्तते। सम्यक्। वा अर्थात् विभाषा, सा च विभाषा व्यवस्थितविभाषा वर्तते। क्वचित् व्यवस्थितविभाषयापि कार्याणि भवन्ति इति अवंस्फोटायनस्य इत्यादितः आरभ्य वयं पठन्तः स्म एव। सम्यक्। तद्धितेषु वा ततः प्राक्तनप्रकरणेषु वा व्यवस्थितविभाषया अस्माभिः इष्टानि कानिचन कार्याणि तत्र तत्र साधितानि। सम्यक्। तर्हि तत्र उच्यते घञ् अपि च न भवति। किमुच्यते? घञ् अपि च न भवति इति अर्थः व्यवस्थितविभाषयैव लब्धः भविष्यति इत्येकं। ल्युटि वलादावार्धधातुके च विकल्पः। ल्युटि परतः वलादावार्धधातुके नाम तादृश आर्धधातुसंज्ञकः परतः यदा भवति, यः वलादिः भवति, तत्र विकल्पः, तत्र विकल्पेन अजेः वि इति आदेशः इति अपेक्षितः अयमपि अर्थः व्यवस्थितविभाषयैव लप्स्यते इति तत्र उच्यते। यतोहि वलादावार्धधातुके तत्र अस्माभिः अग्रे गत्वा वि आदेशयुक्तम् अपि रूपं साधनीयं, वि इत्यादेशाभावयुक्तमपि रूपं साधनीयं भविष्यति। सम्यक्। अतः तत्र नाम एतादृशः अर्थः नाम वलादावार्धधातुके विकल्पेन अयं वि इति आदेशः स्यात् इति व्यवस्थितविभाषयैव अत्र साधयितुं शक्यते। किञ्च घञ् अपि अर्थात् घञ् प्रत्यये परतः अपि अपि अप इति प्रत्यये च परतः अयम् आदेशः न भवति इत्यसौ अर्थः अपि व्यवस्थितविभाषयैव अत्र सङ्कलयितुं शक्यः इति भावः। अत्र विनिगमकं तु अग्रे उच्यमानमस्ति प्रायः इति चिन्तयामि। कथयति? अन्यत्र तु आर्धधातुके नित्यम् एवम् एवं नाम वलादावार्धधातुके विकल्पेन अन्यत्र तु नाम वलादिः आर्धधातुसंज्ञकः परतः यत्र नास्ति तत्र तु नित्यं वि इति आदेशः। सम्यक्। अतः कथयति इति नाम नित्यम् इति भाष्यकैयटयोः स्थितं नाम इति मया नोच्यते इति भाष्यकारेण तत् व्याख्यात्रा प्रसिद्धेन कैयटाचार्येण च उच्यते इति भावः। सम्यक्। तदाह नाम वलादावार्थधातुके वेश्यते इति मूले उक्तं खलु। नाम अजेः वि इत्ययमादेशः वलादावार्धधातुके नाम वलादिः आर्धधातुकसंज्ञकः यदा परतः वर्तते तदा विकल्पेन सम्यक् तदा विकल्पेन भवति। वलादावार्धधातुके वेश्यते विकल्पेन इष्यते इत्युच्यते। सम्यक्। कथयति? उक्तव्यवस्थितविभाषोपलक्षणमिदं नाम व्यवस्थितविभाषा या उक्ता अधुनैव च अस्माभिः या प्रतिपादिता तस्याः उपलक्षणभूतम् इदं यद् अत्र उच्यमानं वर्तते इति भावः। नाम तया व्यवस्थितविभाषया इदम् उपलक्ष्यते अथवा इदम् अत्र अस्माभिः ज्ञातं भवति अथवा ज्ञाप्यते इति भावः। सम्यक्। एवञ्च तत्र वि धातोः परतः लिटि वयं जानीमः नाम अजधातोः परतः लिटि
सति वयं जानीमः कदा कदा लिटः स्थाने कः कः लिटः स्थाने विहितः आदेशः वलादित्वं भजते इति चेत् मध्यमपुरुषस्य एकवचने वलादित्वम् अस्ति थलः, किञ्च उत्तमपुरुषस्य द्विवचने बहुवचने चापि वस् मस् इति भवति खलु, तयोरपि वलादित्वम् अस्ति। अतः येषु त्रिषु वलादिषु परेषु अज इत्यस्य वि इति आदेशः विकल्पेन भविष्यति। अतः अवधानं कर्तव्यं, येषु स्थलेषु नाम अजादेश नाम अजादेशः यः वि अस्ति, वि इति आदेश पक्षे अपि रूपाणि भविष्यन्ति, तदभावे अपि रूपाणि भविष्यन्ति इति। समीचीनम्। अग्रे किं कथयति पश्यामः। विवाय, मूले उक्तं खलु विवाय इति कथयति। लिटो णलि विवक्षिते विभावे, लिटः स्थाने णलि विवक्षिते विभावे नाम विभाव नाम तत्र अज इत्यस्य स्थाने वि इति आदेशः भवति। विभावे सति णलि द्वित्वे नाम विवक्ष, अत्रापि विवक्षायां सत्यामेव आदौ एव वि इति सम्पाद्यः, तदनन्तरं णल् विधेयः। सम्यक्। णलि द्वित्वे का स्थितिः जायते द्वित्वे सति? वि वि अ अभ्यासहरस्वे वि वि अ अचोन्यणिति वृद्धौ अपरः यः वि अस्ति तत्र ईकारस्य ऐ इति वृद्धिवर्णः आगच्छति। सम्यक्। वि वै अ आयादेशः वि व आय अ विवाय इति भावः इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः द्विवचने विव्यतुः इत्यस्ति। कथयति विभावे सति अतुसि अपि च अजधातुः कस्मिन् अर्थे पठितः तदपि बुद्धौ स्थापनीयं। गतिक्षेपणयोः गत्यर्थकः क्षेपणार्थकश्च वर्तते। सम्यक्। आम्। अग्रे विभावे सति द्विवचने उच्यमानं वर्तते। अतुसि वि अतुस् द्वित्वे वि वि अतुस् अभ्यासहरस्वे वि वि अतुस् असंयोगाल्लिट्कितित्वात् गुणाभावे असंयोगाल्लिट्कित् नाम गुणः न भवति। एवं खलु। इगन्तस्य अङ्गस्य गुणः सार्वधातुकार्धधातुकयोः इत्यनेन प्राप्तः भवति खलु। अतः अत्र ईकारस्य गुणो न भवति, यतोहि कित्वं वर्तते। वि तथैव तिष्ठति खलु। अतः का स्थितिः जायते? वि वि अतुस्। अस्याम् अवस्थायाम् अचिष्णुधातु भ्रुवां योर्यङ् इत्यनेन सूत्रेण इयं प्राप्तः भवति, परन्तु सः अपि अत्र न भवति, इयण एव भवति। तत् कथयति व्याख्याता इयङपवादे नाम इयङः अपवादे एरनेकाचः इति यणिरूपं नाम एरनेकाचो संयोगपूर्वस्य इति सूत्रद्वयमपि अस्माभिः तत्र शब्दाधिकारे पठितम्। यणि सति रूपं भवति। अतः तत्र किं भवति चेत् वि व य अतुस् विव्यतुस् सस्य ऋत्वे विसर्गे सति विव्यतुः इति प्रथमपुरुषस्य द्विवचने रूपं सिद्धं भवति। एवं खलु। ततः एवम् उसि विव्युः इति रूपम् इति अग्रे उच्यते। नाम झेः स्थाने उस् भवति, तत्रापि समाना एव प्रक्रिया। वि वि उस् वि उस् विव्युस् सस्य ऋत्वे विसर्गे सति विव्युः इति रूपं सिद्धं भवति। एवञ्च प्रथमपुरुषस्य रूपाणि अस्मत्पुरतः लब्धानि। विवाय विव्यतुः विव्युः इत्येवं रूपेण। अधुना अत्र
अस्माभिः केचन सैद्धान्तिकाः विचाराः अग्रे पठिष्यन्ते। तदर्थम् अवतरणिकारूपेण व्याख्याता यत् कथयन्नस्ति तद् अवधानेन बुद्धौ अस्माभिः स्थापनीयं। समीचीनं कथयति। ननु विव्यतुः विव्युः इत्यत्र द्विवचने बहुवचने च द्वितीयवकारस्य यकारात्मक हल्परकत्वात् तस्मात् परतः यकारः हल् रूपः अस्ति खलु। उपधायाञ्च इति इकारस्य दीर्घः स्यात्। उपधायाञ्च इति उक्तं खलु। रोरुपधाया इकः दीर्घः स्यात् इति उच्यते खलु तत्र। एवं किल। तत्र प्रायः पूर्वम् इदं सूत्रं पठितमेव अस्माभिः उपधायाञ्च। अतः कः तत्र धातुः आसीत् स्मर्यते वा? उपधायाञ्च। आम्, तत्र तदेव कुर्द् खुर्द् ऊर्द् ऊर्द् इत्यपि आसीत्। ऊर्द् ऊर्द् ऊर्दते ऊर्देते ऊर्दन्ते इत्यादीनि रूपाणि साधितानि। धातोः उपधाभूतयोः रेफहकारयोः हल्परयोः परतः इकः दीर्घः स्यात् इत्येवं खलु। तादृशी स्थितिः अत्र लभ्यमाना वर्तते। सम्यक्। अतः किं कथयति? इकारस्य दीर्घः स्यात् खलु। नाम विव्यत् इत्यत्र द्वित्वानन्तरमपि धातुत्वं तु अस्ति एव खलु तस्य। अतः वि इत्यत्र यः इकारः वर्तते तस्य इकारस्य विव्यतु इत्यत्र उपधायाञ्च इत्यनेन दीर्घः स्यात्। यतोहि उपधायाञ्च इत्येतस्मिन् सूत्राय यानि यानि निमित्तानि अपेक्षितानि तानि सर्वाणि अपि निमित्तानि अत्र उपलभ्यमानानि सन्ति। अतः सम्यक् कथयति। ईकारस्य दीर्घः स्यात् इत्याशङ्क्य ईकारस्थानिकस्य नाम ईकारस्थानिकः यः अस्ति यकारः नाम वि अतुस् इत्यत्र अथवा वि उस् इत्यत्र ईकारस्य स्थाने खलु यकारः विहितः एरनेकाचो संयोगपूर्वस्य इत्यनेन यणा सः यकारः आगतः खलु। तदेव कथयति यकारस्य अचः परस्मिन् इति स्थानिवत्वेन। अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति खलु उच्यते। अचः परस्मिन् इति स्थानिवत्वेन द्वितीयवकारस्य हल्परकत्वाभावात् नाम द्वितीयः यः वकारः तत्र वर्तते तस्मात् परतः नाम यस्य उपधाभूतः इक् अपेक्षितः भवति तस्मात् हल्परकत्वमेव न लभ्यते। यतोहि उपधायाञ्च इत्येतस्य कृते वकारात् परतः अपि हल् अपेक्षितः। रेफात् अथवा वकारात् परतः हल् अपेक्षितः भवत्येव। समीचीनम्। अतः स्थानिवद्भावेन इदानीं परतः यकारः नास्ति, स्थानिवद्भावेन तत्र अकारः आगतः वर्तते। सम्यक्। अतः तस्मिन् वकारे परे नाम तादृशे वकारे परे इकारस्य उपधाभूतस्य नाम उपधाभूतस्य अहं कथयन्नस्मि, व्याख्यायां नास्ति, परन्तु उपधायाञ्च इत्यस्य सूत्रस्य अर्थः उपस्थितः वर्तते यदि तर्हि अत्र क्लेशः एव नास्ति अवगमने। इकारस्य उपधाभूतस्य न दीर्घः नाम दीर्घः भवितुं नार्हति इति परिहरति इति परिहारं करोति। किम् अत्र वकारस्येत्यादि अच् परकत्वमित्यन्तं। सम्यक् मूले द्रष्टव्यम्। अत्र वकारस्य हल्परत्वात् उपधायाञ्च इति दीर्घे प्राप्ते अचः परस्मिन् इति स्थानिवद्भावेन अचपरकत्वं। सम्यक् इति सिद्धान्तः। नाम इदं समाधानं यद्यपि व्याख्यात्रा उक्तमेव, परन्तु व्याख्यात्रा स्वकीये पूर्वपक्षे एव अस्य सिद्धान्तस्य अन्तर्भावः कृतः।
एवं खलु? तदेव मूले उक्तं खलु, अत्र वकारस्य हल्परत्वात् उबधायाञ्च इति दीर्घे प्राप्ते, एवं खलु? अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावेन अच्परकत्वं, नाम अच्परकत्वम् अस्ति, हल्परकत्वं नास्ति इति भावः। उबधायाञ्च इत्यस्य कृते तु वकारात् परतः हल् अपेक्षितः, परन्तु स्थानिवद्भावेन इदानीं यः यकारः ईकारस्य स्थाने आगतः सः यकारः ईधर्मं लभते, अर्थात् स्वरधर्मं लभते। स्वरपरकत्वं न भवति इति कृत्वा तत्र नाम उपधायाञ्च इत्यस्य शास्त्रस्य प्रवृत्तिरपि न भवति। रक्षिताः भवामः वयं वि इत्यस्य इकारस्य दीर्घात्। अतः विव्यतुः विव्युः इत्येव भवति। वीव्युः वीव्यतुः वीव्युः इति दीर्घ ईकारयुक्तः अनिष्टः प्रयोगः न भवति। सम्यक्। ततः इदानीम् अत्र पुनः पूर्वपक्षः वर्तते, तस्य पुनः च समाधानं वर्तते। कथयति, ननु दीर्घविधौ न पदान्त इति निषेधात् कथमिह यकारस्य स्थानिवत्वं वा न वा? न पदान्तद्विर्वचनवरेलोपस्वरसवर्णानुस्वार दीर्घविधौ अचः परस्मिन् पूर्वविधौ इति न भवति इति अस्माभिः तत्र पूर्वं पठितम्। एवं खलु? तदेव अत्र कथयन् अस्ति। नाम अत्र स्थानिवद्भावः एव न भवति, तस्य निषेधः खलु उच्यते। यतोहि दीर्घविधिः एषः वर्तते, दीर्घविधिः एषः वर्तते इति कृत्वा स्थानिवद्भावस्य अभावद्वारा, नाम स्थानिवद्भावः अत्र न प्रवर्तते कृत्वा उपधायाञ्च इत्यस्मै सूत्राय अत्र अवसरः लभ्यते एव खलु। अतः उपधायाञ्च इत्यस्मै अत्र अवसरः लब्धः भवति इति कृत्वा दीर्घः स्यादेव खलु इत्याशङ्क्य निराकरोति। नाम पुनः एतादृशीम् आशङ्कां कृत्वा निराकरोति, तत्र निराकरणं करोति, समाधानं करोति। किं? न च न पदान्तेति निषेध इति मूले पश्यन्तु, उक्तं खलु। न च न पदान्त इति निषेधः व्याख्याता कथयति शङ्क्यः इति शेषः, नाम अयं निषेधः न शङ्क्यः। कुतित्यतः स्वरदीर्घेति मूले पश्यन्तु। स्वरदीर्घयलोपेषु लोपाजादेश एव स्थानिवत् इत्युक्तेः। सम्यक्। वार्तिकमिदं, नाम वार्तिककृते इति शेषः, वार्तिककृता इति उक्तं वर्तते। नाम स्वरदीर्घयलोपेषु, नाम न पदान्त इत्यस्मिन् सूत्रे स्वरविधौ अपि स्थानिवद्भावः निषेधितः, दीर्घविधावपि यलोपविधावपि निषेधः उक्तः, एवं खलु। अतः एषु त्रिषु विधिषु यदि अजादेशः लोपाख्यः वर्तते, एवं खलु, नाम अचः स्थाने लोपाख्यः यदि आदेशः जायते तदा एव न स्थानिवत्, तदा एव स्थानिवद्भावस्य निषेधः, नान्यत्र। अत्र दीर्घविधौ तु ई स्थाने लोपादेशः जायते वा? न खलु। कः आदेशः जायते? यकारादेशः जायते, यणादेशः जायते। अतः अत्र न पदान्त इति सूत्रं न प्रवर्तते, नाम इति निषेधः न प्रवर्तते। वार्तिकसामर्थ्यात् स्वरदीर्घयलोपेषु लोपाजादेशः एव न स्थानिवत् इत्युक्तेः, नाम इति वार्तिकोक्तेः। अतः किं फलितम्? अत्र स्थानिवद्भावः भवति वा न वा? भवत्येव इति फलितम्। सम्यक्। तेन हलप्रकत्वाभावात् उपधायाञ्च इत्यस्य अप्रवृत्त्या अपेक्षितं विव्यतुः विव्युः इत्यादिरूपं लभ्यते। सम्यक्। इत्यादीनि रूपाणि लभ्यन्ते अपेक्षितानि इति कश्चन विशेषः।
सम्यक्। एवञ्च एतावता ये सैद्धान्तिकाः विचाराः अत्र अस्माभिः विहिताः, ते इमे सैद्धान्तिकाः विचाराः तत्र अजधातोः प्रथमपुरुषस्य एकवचनसम्बद्धाः, प्रथमपुरुषस्य एकवचनेन सम्बद्धाः इमे विचाराः अस्माभिः अत्र कृताः। समीचीनम्। इदानीं द्विवचनस्य विशेषः आरब्धो भवति। द्विवचनस्य रूपाणां सिद्धिः मूले यद्यपि दूरे वर्तते, मया ह्यः अपि उक्तमासीत्, 1700तमं पृष्ठं पश्यन्ति यदि मोतिलाल् बनारसिदास् इति प्रकाशनम् अस्ति, अथवा तत्र ऋतोबहारद्वाजस्य इति सूत्रे भवन्तः पश्यन्ति यदि, तत्रापि एका कारिका अस्ति, तस्याः व्याख्यानात् परं तत्र त्रयं रूपत्रयं दत्तमस्ति मध्यमपुरुषस्य एकवचने, विवयिथ विवेथ आजिथ इति। तर्हि अस्माभिः अत्र मध्यमपुरुषस्य एकवचने त्रीणि रूपाणि साधनीयानि वर्तन्ते। अयं तु सिद्धान्तः पूर्वं श्रुत एव, यत् व्यवस्थितविभाषया वलादावार्धधातुके विकल्पेन अज इत्यस्य वि इति आदेशः भवति इत्येतत्तु अस्माभिः श्रुतमेव, एवं खलु। तत्र थल् वलादिरार्धधातुकः वर्तते आदेशः, सम्यक्। अतः विकल्पेन वि आदेशः भविष्यति। अतः यस्मिन् पक्षे वि आदेशः न, तत्र तु आजिथ इति रूपं साधयिष्यते। तस्य च साधनाय भवतां क्लेशोऽपि नास्ति। परन्तु वि इति आदेशपक्षे अपि रूपद्वयं, विवयिथ विवेथ, नाम विवयिथ इति इटपक्षे रूपं, विवेथ इति इडभावपक्षे रूपम् अस्माभिः अग्रे साधयिष्यते। अतः एतत् पौर्वापर्यसम्बन्धः मया आदौ एव एतदर्थमुक्तः, यत् अग्रे ये सिद्धान्ताः अस्माभिः अपि च अतीव मुख्याः सिद्धान्ताः अस्माभिः ये ज्ञातव्याः वर्तन्ते, तेषां सिद्धान्तानां सरलतया स्फुटतया अवगमनं भवेत्, निर्भ्रान्तं चावगमनं भवेत् इत्येतदर्थं। समीचीनम्। आम्, तर्हि कथयति अग्रे, थलि एकाच इति मूले पश्यन्तु। थलि एकाचः इति इणनिषेधे प्राप्ते इति। नाम थलि परतः एकाचः, एकाचः नाम कः? किं सूत्रं प्रति इदम् इङ्गितं ग्रन्थकारस्य इति चेत् सङ्ख्यामपि दत्तवान् एव स्फुटतया। इति चेत् एकाच उपदेशेनुदात्तात् इति। सम्यक्। अतः तत्र इति इणनिषेधे प्राप्ते, नाम तत्र अस्माभिः पठितमेव खलु, उपदेशे यः धातुः एकाच् अनुदात्तश्च, तस्मात् परतः विद्यमानस्य वलादेः आर्धधातुकस्य इडागमः न भवति इत्युच्यते। कथम् अस्य अनुदात्तत्वम्? एकाच्त्वं तु वर्तते, कथयति व्याख्याता। अजधातोः अनुदात्तोपदेश अनन्तरभावे अपि, अजधातुः यः अस्ति सः यद्यपि अनुदात्तोपदेशः नास्ति, सम्यक्, सः तस्य अनुदात्तत्वं नास्ति, यतोहि तत्र अस्माभिः पूर्वम् ऊदृदन्तैः इत्यादिभिः धातुभिः परिगणनं कृतं वर्तते खलु। नाम कः धातुः उदात्तः, कः धातुः अनुदात्तः, सम्यक्। कथयति अजधातोः अनुदात्तोपदेश अनन्तरभावे अपि, नाम अनुदात्तोपदेशेषु अजधातुः नान्तर्भवति। कथयति वि इति तदादेशो अनुदात्तः, नाम वि इति यः आदेशः वर्तते सः तु अनुदात्तः अस्त्येव। कुतः? कथयति
अजन्तेषु चतुर्दश भिन्नधातूनाम् अनुदात्तत्व अभ्युपगमादिति भावः। इदानीम् ऊर्ध्वदन्तैः इत्यादि कारिकाणाम् अर्थः यदि स्पष्टः वर्तते तर्हि अत्रत्यः विचारः अपि क्षणाभ्यन्तरे एव अस्माभिः अवगन्तुं शक्यते, तत्र क्लेशः एव नास्ति। एवं खलु ऊर्ध्वदन्तैर्यौतिरुक्षुणु शीं स्नोनुक्षु श्वीडीं षिभिः व्रीङ्भ्याञ्च विना एकाचः अजन्तेषु निहिताः स्मृताः। नाम तत्र धातौ ये परिगणिताः ऊर्ध्वदन्तादयः तेषु तान् विहाय अन्ये ये एकाचः वर्तन्ते अजन्ताः च अजन्तेषु ये एकाचः वर्तन्ते ते निहिताः, नाम ते अनुदात्ताः वर्तन्ते इत्युच्यते। एवं खलु इति तत्र कारिकायाः अर्थः दृष्टः। तदेव स एव अत्र भावः उच्यमानः वर्तते। नाम अजन्तेषु ऊर्ध्वदन्तादिचतुर्दश भिन्नधातूनाम् अनुदात्तत्वात् अभ्युपगमादिति भावः। नाम तर्हि तेषु नाम प्रथमकारिकायाम् उदात्ताः ये परिगणिताः चतुर्दश तेषु अयं वि नान्तर्भवति। अतः अस्य वि इत्येतस्य अनुदात्तत्वं वर्तते। सम्यक्। तेन किम् एकाच उपदेशेऽनुदात्तात् इति निषेधः अत्र प्रवर्तते। उपदेशे एकाचः अनुदात्तश्च यः धातुः वर्तते तस्मात् परतः वरादेः आर्धधातुकस्य इडागमो न भवति इति अस्माभिः पूर्वं पठितं वर्तते खलु। अतः कारणात् प्रकृते इटः निषेधः प्राप्तः भवति। अतः विवयिथ इति यद् अग्रे एकं रूपं साधनीयम् अस्माभिः, नाम त्रिषु रूपेषु इदमपि अन्यतमम् एकं यद् रूपं साधनीयं तन्न सिद्ध्येत्। नाम यतोहि तस्य सिद्धिः कदा भविष्यति, यदा वि थल् वि थ इत्यवस्थायाम् इडागमः भविष्यति, वि इथ धातोः गुणः भविष्यति, विवे इथ अयादेशः भविष्यति, विवय इथ विवयिथ इति रूपम् इडागमे सत्येव लप्स्यते। अन्यथा विवेथ इति तु अस्ति एव यत्र इडागमः न भविष्यति। परन्तु एकाचोपदेशेऽनुदात्तात् इति इणनिषेधः अत्र प्राप्तः वर्तते। तदेव उक्तं थलि एकाचः इति इणनिषेधे प्राप्ते, नाम इडः निषेधः अत्र सम्प्राप्तो वर्तते इति भावः। समीचीनम्। तर्हि इतः अग्रे अस्माभिः यानि त्रिचतुराणि सूत्राणि पठ्यमानानि वर्तन्ते, पठिष्यमाणानि वर्तन्ते, तैः सूत्रैः अस्माकम् अत्र इडागमविकल्पः सिद्धः भविष्यति। किञ्च न केवलः इडागमविकल्पः परन्तु अन्यापि महती काचित् व्यवस्था तत्र इडागमसम्बन्धिनी अस्माभिः ज्ञाता भविष्यति। उपयोगिनी च व्यवस्था या च अग्रे प्रकरणे अस्माभिः स्मरणे स्थापनीया भविष्यति। न केवलमत्रैव प्रकरणेषु, नाम भवादिप्रकरणे एव न केवलं परन्तु इतरत्रापि प्रकरणेषु एषा व्यवस्था विकल्पेन इडागमव्यवस्था अस्मान् सहकरिष्यति, अस्माकम् उपयोगाय भविष्यति। सम्यक्। आम्, तर्हि सद्यः तु अत्र नाम इडागमस्य निषेधः एकाच उपदेशेऽनुदात्तात् इत्यनेन प्राप्तः वर्तते। अधुना अग्रे सूत्रं पठ्यमानं वर्तते। तत् सूत्रं किमर्थं पठ्यमानं वर्तते, किञ्च तेन उच्यमानं वर्तते इति तत् सूत्रं पठित्वैव वयं ज्ञास्यामः। सद्यः तु अस्माकं बुद्धौ एवं भवतु।
वि वी थ थल् एवं खलु। यतोहि सिपः स्थाने लिटः स्थाने मध्यमपुरुषे सिप् सिपः स्थाने च परस्मैपदानां णलधसु स्थलधसु नल्पमाः इत्यनेन थल् इति प्रत्ययः, थलः च थ इति अवशिष्यते, एवं खलु। अतः तत्र एकाच उपदेशेनुदात्तात् इत्यनेन सूत्रेण इटः निषेधः सम्प्राप्तः वर्तते अस्यां स्थितौ। अस्यां स्थितावेव तत्र अग्रे सूत्रम् आरभ्यमाणं वर्तते। तच्च सूत्रं वयं पठामः सम्यक्। तेन किमुच्यते चेत् आदौ सूत्रं पठामः। कृ सृ भृ वृ स्तु दृ सृ शुवो लिटि एवमस्ति सूत्रम्। तत्र सूत्रे द्वे पदे स्तः। कृ सृ भृ वृ स्तु दृ सृ शुवः इत्येकं पदं। प्रथमा विभक्तेः नैव पञ्चमी विभक्तेः एकवचनान्तम् इदं भवति। लिटि लिटि इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। समीचीनं। कथं विग्रहः प्रथमस्य पदस्य तत्र अवधानं कर्तव्यं। व्याख्याता कथयति कृ सृ भृ वृ स्तु दृ श्रु सृ सृ श्रु इत्यष्टानां समाहारद्वन्द्वात् पञ्चमी। सम्यक् समाहारद्वन्द्वः अस्ति। अतः विग्रहः कथं कृश्च सृश्च भृश्च वृश्च स्तुश्च दृश्च सृश्च श्रुश्च इत्यपि वक्तुं शक्यते। पुल्लिङ्गे यदि वक्तव्यं तर्हि वस्तुतः कृश्च सृश्च इति पुल्लिङ्गे वक्तुं न शक्यते, विभक्तिकार्यं तत्र भवेत् खलु। यथा पितृ इत्यस्य पिता इत्युच्यते, तद्वत् का च सा च भा च वा च इति कृ सृ भृ वृ एते चत्वारः धातवः एवं वक्तव्यः वस्तुतः। स्तुश्च दृश्च सृश्च श्रुश्च एते तु एवं वक्तुं शक्यन्ते। भवतु। व्याख्याता कथयति लिटि इति षष्ठ्यर्थे सप्तमी। लिटि नाम सूत्रे लिटि इति सप्तम्यन्तं खलु दृश्यते। तत्र षष्ठ्यर्थे सप्तमी वर्तते। अपि च समाहारद्वन्द्वे भवन्तः नाम प्रथमे पदे समाहारद्वन्द्वात् पञ्चमी विभक्तिम् अवगतवन्तः स्युरेव खलु। कृसृ भृ वृ दृशु दृसृश्रुवः एवं पञ्चम्याम् अस्परतः भवति, उमनादेशः भवति। अतः श्रुवस् सस्य रुत्वविसर्गे सति श्रुवः एवं रीत्या श्रूयते। नाम कृसृ भृ वृ स्तु दृशु श्रुवः एवं रीत्या पञ्चमी अत्र श्रूयते। सा च व्यवस्था अस्माभिः एतद् शब्दाधिकारे विस्तरेण पठिता वर्तते। समीचीनं। ततः अग्रे उच्यते। नाम किम् अत्र अनुवर्तते इति कथयति। नेड् वशीकृति इत्यतः नेति इडीति च अनुवर्तते इत्यस्ति। सम्यक्। तदाह एभ्य इति सूत्रार्थः द्रष्टव्यः। एभ्यः नाम एते क्रादयः ये अष्टौ परिगणिताः। कृ आदौ येषान्ते क्रादयः ये अष्टौ इमे परिगणिताः तेभ्यः। सम्यक्। कथयति एभ्यः लिटः इण् न स्यात्। एभ्यः परतः यः लिट् अस्ति तस्य इट् न भवति, इडागमः न भवति इति। तर्हि भवन्तः चिन्तयेयुः, भोः एतस्य सूत्रस्य अत्र पठनस्य आवश्यकता का वा न वा? कृ सृ भृ वृ स्तु दृ सृ श्रु इमानि एते ये अत्र धातवः अष्टौ पठिताः, एतेषु क्वास्ति अजधातुः अथवा क्वास्ति वी धातुः? किमर्थं लिटः इणनिषेधाय इदमत्र पठ्यते? अस्माभिः तु वि थल् इत्यवस्थायां खलु अग्रे विमर्शः कर्तव्यः।
अत्र तु सः न अजधातुः वर्तते, न च तस्य आदेशो वा परिगणितः एतेषु अष्टसु इति चेत् तादृशी शङ्का यदि सद्यः बुद्धौ अस्ति, बुद्धौ भवतु, परन्तु अग्रे श्रोतव्यं, समाधानं भविष्यति। आम्, सूत्रार्थः दृष्टः खलु। एभ्यः लिटः इण न स्यात्, नाम एते ये सन्ति अत्र धातवः परिगणिताः, तेभ्यः परतः यः लिट् वर्तते तस्य लिटः तत्र इडागमः न भवति। सम्यक्। तत्र उदाहरणानि अपि अग्रे द्रक्ष्यन्ते। ससृव, ससृम, बभ्रम, चक्रुव, चक्रुम इत्यादीनि उदाहरणानि अग्रे अस्माभिः पठिष्यन्ते अस्य सूत्रस्य। परन्तु अत्र कुतः इदं पठ्यते इति चेत् अत्र बहुविधं विशेषं वयं ज्ञास्यामः, अतः सद्यः श्रोतव्यम्। आम्, अग्रे व्याख्याता किं कथयन्नस्ति इति पश्यामः। ननु एकाच उपदेशेनुदात्तात् इति श्युकः किति इति च सिद्धे किमर्थम् इदं सूत्रम्? सम्यक्। नाम कृ सृ भृ इत्यादयः अष्टौ धातवः पठिताः खलु। तत्र लिटः इणनिषेधः वक्तव्यः खलु। सः इणनिषेधस्तु एकाच उपदेशेनुदात्तात् इत्यनेनैव खलु सिद्ध्यति। कृ सृ भृ वृ इत्येतेषु एकाच उपदेशेनुदात्तात् इत्यनेनैव सिद्ध्यति। पुनः स्तु श्रु स्तु दृ शु श्रु इत्येतेषु च इत्येतेषां च इटः निषेधः श्युकः किति इत्यनेन च सिद्ध्यति। तत्र अस्माभिः एकाच उपदेशेनुदात्तात् इति सूत्रं तु पठितं वर्तते। सम्यक्। श्युकः किति इति सूत्रं पठिष्यते। किं तेन उच्यते इति चेत् तत्र षि षि इति एकाचयः धातुः, तस्मात् उगन्ताच्च, नाम उगन्तः यः धातुः तस्माच्च परतः गित् कितोः इट् न स्यात्, नाम इडागमः न भवति। षि इत्येतस्य उगन्तानाञ्च किति प्रत्ययः किति प्रत्यये परतः इडागमः न भवति इत्युच्यते। कित्परकत्वमेव अपेक्षितं, गित् इति न कित् एव इत्युच्यते। तर्हि तेनैव खलु अत्र सिद्धं भवति। तर्हि किमर्थम् इदं सूत्रं कृ सृ भृ इति अस्तु अङ्गीकुर्मः। अज वि इत्यनेन सह सम्बन्धः नास्ति, सद्यः इति शङ्का अस्माकं, नाम अजधातोः वि इति आदेशे सति लिटि मध्यमपुरुषस्य एकवचने सम्बन्धः नास्ति। तथापि मध्ये इदं सूत्रम् आरब्धं। यदर्थम् आरब्धं नाम कृ सृ इत्येतः एतस्मात् परतः लिटः इण्निषेधः भवतु, चक्रुव चक्रुम इत्यादीनि रूपाणि सिद्धानि भवेयुः, तदर्थम् इदम् आरब्धं। तदपि कुतः? यतोहि एकाचोपदेशेनुदात्तात् श्युकः किति इत्येतत् सूत्रद्वयेन एव प्रकृते कृ सृ इत्यादीनां स्तुदृ इत्यादीनां च इणनिषेधः भवत्येव खलु लिटः इत्यत आह। नाम किमर्थम् इदम् इत्यत आह नाम कथयति। क्रादीनाम् इति मूले पश्यन्तु। क्रादीनां चतुर्णां ग्रहणं नियमार्थं सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति इति अस्माभिः पूर्वं श्रुतं वर्तते। नियमलक्षणम् असकृतश्रुतं वर्तते। अतः प्रकृते अपि सिद्धे सति नाम इण्निषेधः सिद्ध एव अस्ति, तथापि अयं विधिः आरब्धः। किमर्थम् आरब्धः? कश्चन नियमः अत्र विवक्षितः वर्तते सूत्रकारेण। तदर्थम् अयं नियमः अत्र अयं निषेधः पुनः आरब्धः वर्तते। कः नियमः? उक्तमेव खलु मूले, किं क्रादीनां चतुर्णां ग्रहणं नियमार्थम्। आम्, नियमार्थमित्युक्तं। किमर्थं कः नियमः इति न उक्तं। व्याख्याता कथयति कृ सृ भृ उर् इत्येतेषामित्यर्थः नियमस्वरूपमाह। नाम कः नियमः? तस्य स्वरूपं किं नियमस्य तद् अग्रे कथयति। किं प्रकृत्याश्रय इत्यादि मूले पठामः एकवारं। प्रकृत्याश्रयः प्रत्ययाश्रयो वा यावान् इणनिषेधः सः लिटि चेत् तर्हि क्रादिभ्य एव नान्येभ्यः इति। एवं नाम
प्रकृतेः आश्रयम् आदाय अथवा प्रत्ययस्य आश्रयम् आदाय यावानपि इणनिषेधः उक्तः वर्तते सः लिटि यदि भवेत् तर्हि क्रादिभ्यः एव, नाम क्रादयः अत्र ये सूत्रे पठिताः वर्तन्ते अष्टौ, तेभ्यः एव क्रादयः ये प्रथमतया चत्वारः पठिताः वर्तन्ते कृसृ भृ वृ, तेभ्यः एव न तु अन्येभ्यः इति भावः, इति नियमार्थः। व्याख्यातारं पश्यामः। कृ सृ भृ इत्येतेषां त्रयाणाम् अनुदात्तोपदेशान्तरभूतानाम् एकाच उपदेशेऽनुदात्तात् इति यः प्रकृत्याश्रयः निषेधः, एवं खलु, एकाच उपदेशे अनुदात्तात् सः इणनिषेधाय प्रकृतिम् आश्रित्य निर्णयं करोति खलु। नाम एते धातवः सन्ति, एते धातवः यदि तत्र तत्र वर्तमानाः वर्तन्ते तर्हि ततः परतः विद्यमानस्य बलादेः आर्धातुकस्य इडागमः न भवति इति खलु उच्यते। अतः एकाच उपदेशेऽनुदात्तात् इत्येतस्य कृते प्रकृतिः अपेक्षिता, धातुरूपा प्रकृतिः अपेक्षिता। कीदृशी? या एकाच भवतु, अनुदात्ता च भवतु, एवं खलु। अनुदात्तत्वं च तत्र भवतु प्रकृतौ, सम्यक् इति निषेधः। कस्य अग्रे कथयति? यश्च वृधातोः शुकः किति इति प्रत्ययाश्रयो निषेधः, एवं खलु। वृधातुः उगन्तत्वं भजते, अतः तत्र शुकः किति इत्यनेन प्रत्ययाश्रयः निषेधः उच्यते, एवं खलु। नाम किति परतः तत्र इडागमः न भवति इति उच्यते। तच्च अग्रे पठिष्यते। शुकः किति इति सूत्रपठनवेलायां ज्ञास्यते इतोपि विस्तरेण। तदुभयमपि यदि लिटि स्यात्, एवं खलु। आम्, तत्र शुकः किति अपि च एकाचोपदेशेऽनुदात्तात् इति उभयोः अपि सम्बन्धः कृ सृ भृ वृ इति चतुर्भिः धातुभिरेव अस्ति। अग्रे ये चत्वारः वर्तन्ते धातवः तेषां तु विषयः अग्रे कथयिष्यते। नाम स्तुद्रु इत्येतेषां विषये तु अग्रे कथयिष्यते। कथयति व्याख्याता। तदुभयमपि, नाम प्रकृत्याश्रयः निषेधः कः? एकाचोपदेशेऽनुदात्तात्। प्रत्ययाश्रयः निषेधः कः? शुकः किति, यस्मै कितपरकत्वमपेक्षितं, सम्यक्। तदुभयमपि यदि लिटि स्यात्, नाम यदि लिटि प्राप्तं स्यात् अथवा लिटि तस्य विधानं कर्तव्यं तर्हि कृ सृ भृ वृ इत्येतेभ्यः एव परस्य लिटो भवति। सः निषेधः एतेभ्यः चतुर्भ्यः परतः विद्यमानस्य लिटः एव प्रवर्तते, सः इणनिषेधः। न तु तदन्येभ्यः परस्य इत्यर्थः। परन्तु ततः अन्ये ये वर्तन्ते तेषाम् अयम् इण्निषेधः न प्रवर्तते इति भावः, सम्यक्। तदन्येभ्यः नाम क्व? एवं खलु। तस्मात् अन्यत् स्थानम् अस्माकम् इदमपि वर्तते खलु, अजवी थ। तर्हि अत्रापि इणनिषेधः न प्रवर्तेत। एकाचोपदेशेऽनुदात्तात् इत्यनेन उच्यमानः इणनिषेधः तत्रापि न प्रवर्तेत, वा न वा? परन्तु अत्र न तु तदन्येभ्यः, तत्र अन्येभ्यः इत्यस्य उदाहरणमेकं दीयमानं वर्तते। किं? तेन बिभिदिव बिभिदिम इत्यादौ, एवं खलु। भिदिरछेदने इति अस्ति खलु, तस्य लिटः उत्तमपुरुषे द्विवचने बहुवचने च रूपद्वयं भवति। बिभिदिव बिभिदिम कथयति इत्यादौ एकाच उपदेशेऽनुदात्तात् इति निषेधः, एवं खलु। बभूव बभूविव इत्यादौ शुकः शुकः किति इति निषेधश्च न भवति। मुख्यः विषयः कः? न भवति। नाम अत्र बभूविव बभूविम इति पूर्वं यत् साधितं तत्र शुकः किति इति निषेधः न प्रवर्तते। प्रत्ययाश्रयम् आदाय यः निषेधः प्रवर्तते, प्रकृतिम् आश्रित्य यः निषेधः एकाच उपदेशेऽनुदात्तात् इति प्रवर्तते, सः
विविधिव विविधिम इत्यादौ न प्रवर्तते इति भावः। यतो नियमः कृतः कः? प्रकृत्याश्रयः अर्थात् एकाचोपदेशेन उदात्तात् प्रत्ययाश्रयः अर्थात् शुकः किति इति यावान् इणनिषेधः अस्ति सः लिटि चेत् तर्हि क्रादिभ्यः एव नान्येभ्यः नाम क्रादिभ्यः एव सः निषेधः प्रवर्तते, अन्येभ्यस्तु न प्रवर्तते इति भावः। सम्यक्। अतः तत्र भिदधातुः अथवा भूधातुः इत्यत्र क्रमशः एकाच उपदेशेन उदात्तात् शुकः किति इति निषेधद्वयं प्राप्तं चेदपि न भवति। कुतः? कृसृ भृवृ इत्यादि नियमसामर्थ्यात् इति भावः। सम्यक्। इति एकः नियमः अत्र ज्ञातः भवति। कृसृ भृवृ इति चतुर्णां धातूनां पाठसामर्थ्यात् नाम अत्र सूत्रे पाठसामर्थ्यात् इति एषः नियमः अत्र ज्ञातो भवति। सम्यक्। इदानीम् अन्येपि चत्वारः धातवः ये पठिताः वर्तन्ते खलु, ते किमर्थं पठिताः? तत्रापि इणनिषेधः एकाचोपदेशेन उदात्तात् अथवा शुकः किति इत्यादिभिः सिद्धः भवत्येव खलु। अतः तेषाम् अत्र पाठः कुतः? स्तु द्रु सृ श्रु एतैः चतुर्भिः धातुभिः अत्र कः नियमः ज्ञाप्यते इति चेत् तदुच्यते अग्रे। अथ स्तुद्रुसृष्वां ग्रहणस्य प्रयोजनमाह। एते चत्वारः अत्र कुतः गृहीताः वर्तन्ते, तस्य प्रयोजनम् अधुना कथयति। किं तत इति कथयति? ततश्चतुर्णां कथयति। तत इति नाम अन्येषाम् इति शेषः, नाम ततः अन्येषां नाम कृसृ भृवृ एतदनन्तरं ये चत्वारः अवशिष्टाः स्तुद्रुसृषु तेषां चतुर्णामिति ग्रहणमिति शेषः मूले, नाम ग्रहणमिति योजनीयं तत्र, नाम ततः अन्येषां चतुर्णां ग्रहणमिति शेषः। ततः नाम अग्रे किमुक्तं? नियमः कथमुक्तः? थलि भारद्वाजनियमप्रापितस्य वमादिषु क्रादिनियमप्रापितस्य च इटः निषेधार्थम्। सम्यक्। एवं खलु। इदानीं प्रकृते भारद्वाजनियमः कः इति आदौ ज्ञातव्यं। तदनन्तरं क्रादिनियमस्तु ज्ञातः एव। क्रादिनियमः कः? क्रादीनां चतुर्णां ग्रहणं नियमार्थं प्रकृत्याश्रयः प्रत्ययाश्रयो वा यावान् इणनिषेधः सः लिटि चेत् तर्हि क्रादिभ्यः एव नान्येभ्यः इति क्रादिनियमः सर्वदा स्मर्तव्यः। अग्रे ज्ञास्यते, अग्रे अपेक्षा भविष्यति अस्य। सम्यक्। अतः प्रकृते अन्येषां चतुर्णां धातूनां तु अत्र क्रादिनियमप्रापितस्य इटः निषेधार्थं किञ्च भारद्वाजनियमप्रापितस्य इटः च निषेधार्थं भवति इति भावः। समीचीनम्। अतः भारद्वाजनियमः कः इति अत्र अस्माभिः आदौ किञ्चित् ज्ञेयं वर्तते। व्याख्यायाम् अग्रे प्रवेशात् पूर्वं भारद्वाजनियमप्रापितम् इटम् आदौ पश्यामः। तदर्थम् एकवारं ऋतो भारद्वाजस्य इति यत् सूत्रं नापि अधुना एतावता पठितं वर्तते, तस्य सूत्रस्य अर्थः द्रष्टव्यः। किं कथयति पश्यन्तु। तासौ नाम तासि प्रत्यये परतः नित्य अनिटः नाम नित्यतया अनिट् यः धातुः ऋदन्तादेव थलः नेट् नाम ऋदन्तादेव परतः यः वर्तते थल् तस्य न इट् भारद्वाजस्य मतेन तेन अन्यस्य स्यादेव। अतः अन्यस्य मते तु अयम्
इट् भवत्येव इति भावः। एतेनैव च विवयिथ विवेथ इति रूपद्वयम् अस्माकं पुरतः लब्धं भविष्यति। सम्यक्। इति भारद्वाजनियमः। नाम ऋतो भारद्वाजस्य इत्यनेन तत्र विकल्पेन इट् यः सिद्धः भवति सः नियमः भारद्वाजनियमः इत्युच्यते। यद्यपि भारद्वाजनियमे तत्र निषेधः एव वर्तते, परन्तु भारद्वाजमते खलु निषेधः, अन्येषां मते तु नास्ति खलु। अतः अन्येषां भारद्वाजस्य च मतं पुरस्कृत्य अस्माकं कृते, अस्मदादीनां कृते तु तत्र विकल्पः एव उपस्थितः भवति। एवं खलु। अतः तत्र उच्यते। अधुना व्याख्यातारम् अनुसरामः। किं कथयति? ग्रहणमिति शेषः। ततः तेभ्यः कृ सृ भृ वृ इत्येभ्यः अन्येषां स्तु द्रु सृ षुवां ग्रहणं थलि तुष्टोऽथ दुद्रोऽथ शुश्रोऽथ शुश्रोऽथ। एकमेकम् उदाहरणमपि प्रदत्तं सर्वस्यापि। स्तु धातोः तुष्टोऽथ लिटि थलि, द्रु धातोः दुद्रोऽथ, सृ धातोः शुश्रोऽथ, शु धातोः शुश्रोऽथ इत्यत्र। नाम एतेषु प्रयोगेषु ऋतो भारद्वाजस्य इति वक्ष्यमाणेन ऋदन्तस्य एव थलि नेट्, नाम ऋदन्तस्य एव थलि परतः न इट्, अन्येषां तु इट् भवेत् इति खलु उच्यते। तत्रापि विकल्पेन, यत् भारद्वाजमते तत् अन्येषां मते तु न। अन्यस्य तु स्यादेव, अन्यस्य अन्यकोटौ एते स्तु इत्यादयः भवन्ति खलु। अन्यस्य तु स्यादेव, अतः इडागमः अत्र स्यात् इति नियमेन प्राप्तस्य इटो निषेधार्थम् इति भारद्वाजनियमं पुरस्कृत्य यः इट् अत्र प्राप्तः तस्य निषेधार्थं कृ सृ भृ वृ इति इत्यत्र स्तु इत्यादीनां चतुर्णां ग्रहणं। सम्यक्। न केवलम् एतावदेव, तुष्टुव तुष्टुम मूले उक्तं खलु, ततश्चतुर्णां थलि भारद्वाजनियमप्रापितस्य वमादिषु एवं खलु। थलि तु भारद्वाजनियमप्रापितस्य, वमादिषु क्रादिनियमप्रापितस्य च इटः निषेधार्थम्। अतः वमादिषु उदाहरणं ददाति। किं कथयति? तुष्टुव तुष्टुम नाम लिटि उत्तमपुरुषस्य एकवचनस्य द्विवचनस्य बहुवचनस्य च रूपं भवति इदम्। एवमेव द्रु सृ षु इत्यत्रापि चिन्तनीयं। कथयति? तुष्टुव तुष्टुम इत्यादौ कृ सृ भृ वृ इत्युक्तेन क्रादिभ्यः एव परस्य लिटः इण् निषेधः, अन्येभ्यस्तु परस्य इटः स्यादेव इति नियमेन प्राप्तस्य इटः निषेधार्थं च एतेषां चतुर्णां ग्रहणम् अस्मिन् सूत्रे भवति इति भावः। तर्हि पश्यन्तु, एतेन अस्मिन् सूत्रे आद्यैः चतुर्भिः धातुभिः नियमः उक्तः यत् प्रकृत्याश्रयः प्रत्ययाश्रयः वा यावानेन निषेधः सः लिटि चेत् क्रादिभ्यः एव न अन्येभ्यः। अपि च अन्ये ये चत्वारः पठिताः तैः तु नियमद्वयस्य निषेधः अत्र क्रियते, नियमः क्रियते। ततश्चतुर्णां थलि भारद्वाज नियमप्रापितस्य इटः निषेधार्थम् इति अध्याहृत्य तत्र प्रथमवाक्यपूर्तिः कर्तव्या। अपि च वमादिषु नाम वम इति प्रत्ययेषु परतः नाम चतुर्षु तत्र चत्वारः धातवः वर्तन्ते खलु स्तु इत्यादयः, तत्र चतुर्णामपि धातूनां विषये सर्वत्र वम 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 इति आगमिष्यति खलु। कथयति? क्रादिनियमप्रापितस्य च इटः निषेधार्थम्। अतः थलि अपि व्यवस्था कृता, वम इति प्रत्यये परतः अपि व्यवस्था, इति आदेशे परतः अपि व्यवस्था कृता इति अत्र एषः क्रादिनियमः अपि च स्त्वादिनियमः एवं खलु। यतोहि प्रथमधातुचतुष्टयेन क्रादिनियमः ज्ञातः भवति, अनन्तरं विद्यमानेन धातुचतुष्टयेन स्त्वादिनियमः ज्ञातः भवति। क्रादिनियमः अयमेव, प्रकृत्याश्रयः प्रत्ययाश्रयो वा यामानेन निषेधः सः लिटि चेत् तर्हि क्रादिभ्यः एव नान्येभ्यः इति। सम्यक्।
तेन तत्र प्रयोजनानि उक्तानि एव खलु। विविधिव विविधिम, बभूविव बभूविम इति पूर्वं सम्यक्। अपि च स्त्वादिनियमः नाम तदेव ततश्चतुर्णां थरि भारद्वाजनियमप्रापितस्य वमादिषु क्रादिनियमप्रापितस्य इटः निषेधार्थम् इति। अत्र क्रादिनियमेन एव यः इट् प्राप्तः भवति तस्य निषेधार्थं चतुर्णां च ग्रहणम् अत्र सूत्रे कृतं वर्तते इति विशिष्टः कश्चन सिद्धान्तः अत्र वर्तते। इतः अग्रे अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। बहु किमपि अत्र इतोपि श्रोतव्यं वर्तते। सर्वान् सिद्धान्तान् तु बुद्धयूवत् स्थापयामः। श्रौत्रार्हन्ति च निर्गुण्णैर्महर्षिभिरहृतिमं तौष्टूयमानोऽप्यगुणो विभृविजयतेतरां पूर्वार्धे कथिताः सूत्रे पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च गुहादिप्रकरणस्य अस्य अष्टसप्ततितमः पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।